वरद सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं घं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ शुक्लां भरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। ॐ अद्य श्री विघ्नेश्वर षोडशनामावली आमि। ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ गणाधिपाय नमः। ॐ धूमकेतवे नमः। ॐ गणाध्यक्षाय नमः। ॐ पारचन्द्राय नमः। ॐ गजाननाय नमः। ॐ वक्रतुण्डाय नमः। ॐ शूर्पकर्णाय नमः। ॐ हेरम्भाय नमः। ॐ स्कन्दपूर्वजाय नमः। ॐ नानाविध परिमल मन्त्रपुष्पाणि समर्पयामि। धूपदीपान् आराधयामि। सुमुखश्च कन्दश्च सुमुखैश्च कदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः। सुमुखैश्च कदन्तश्च कपिलो गजकर्णः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः। धूमकेतुर्गणाध्यक्षो वागचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः। षोडशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च गवेशे निगमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। ॐ।